मीमांसा परिभाषा। सूर्यनारायण वंदे देवी त्रिपुरसुंदरी। गुरून् अधिकतार्थाश्च निरंतरम अह भजे। बालाना शास्त्र सिद्धार्थ लेश बोधाय धीनता। मीमांसा परिभाषेण क्रियते कृष्ण यज्वना। यह खलु महर्षिणा जैमिनिना द्वादशलक्षणया पूर्वमीमांसाया धर्माधर्मो एवानुष्ठानोपयोगित्या विचारिता। तत्र वेदबोधितेष्ट साधनता को धर्मः यथा यागादियः। वेदबोधितानिष्ट साधनता को धर्मः यथा कलंजभक्षणादियः। तयोष्ट वेदः स्मृतियः आचारश्च प्रमाणम्। तत्र वेदः स्वतंत्रं प्रमाणम् इतरो तु वेदमूलकतया। तत्र वेदो द्विविधः मंत्ररूपो ब्राह्मणरूपश्चेति। तत्र प्रयोग कालीनार्थस्मरण हेतुत्या मंत्राणाम् उपयोग इति वक्ष्यते। प्रयोगोऽनुष्ठानम् तत्कालीनेति अर्थः। विधायकं वाक्यं ब्राह्मणम्। तच्छेषोऽर्थवादः। तस्य विधेय प्राशस्त्य प्रतीतिजनं द्वारा विधिवाक्यैकवाक्यत्या प्रामाण्यम् इति वक्ष्यते। तच्चानेक विधम्। कर्मोत्पत्तिवाक्यं गुणवाक्यं फलवाक्यं फलाय गुणवाक्यं सगुण कर्मोत्पत्तिवाक्यम् इत्यादि भेदात्। तत्र येन वाक्येन इदं कर्म कर्तव्यम् इति बोध्यते तत् कर्मोत्पत्तिवाक्यं यथा अग्निहोत्रं जुहोति इति। अत्राग्निहोत्र होमः कर्तव्यत्या विधीयत इति कर्मोत्पत्तिवाक्यम् इदम्। विहिते कर्मणि तदंगत्या द्रव्यदेवता विधायकं वाक्यं गुणवाक्यं यथा दधना जुहुयात् इति। अत्र होमम् उद्दिश्य अंगत्या दधि विधीयत इति गुणवाक्यम् इदम्। कर्मांगत्या विहितत्वम् एव दध्यादेर गुणत्वम्। अत्र होमस्योद्देश्यत्वं नाम मानांतर प्राप्तत्वे सति विधेयान्वयत्या निर्देशत्वम्। तस्यैव मानांतर प्राप्तस्य पुनः कथ्यमानरूपत्वम् अनुवाद्यत्वं दध्यादिगुणान्वयत्या प्राधान्यञ्च। दध्यादेर मानांतराप्राप्तत्वाद् अत्रैव विधेयत्वम्। होमसाधनत्वाच्च होमापेक्षया गुणत्वं पुरुषेणानुष्ठीयमानत्वाच् चोपादेयत्वम्। अत्र मानांतर प्राप्तत्वं मानांतरज्ञातत्वम् अप्राप्तत्वं चाज्ञातत्वम् इति बोध्यम्। उत्पन्नस्य कर्मणः फलाकांक्षाया फलसंबंधबोधको विधि फलविधियः यथा अग्निहोत्रं जुहुयात् स्वर्गकामः इति। अत्र यः स्वर्गं काम्यते स तत्साधनत्वेनाग्निहोत्रनामकं होमः भाव्येत कुर्यात् इति अग्निहोत्रवाक्योत्पन्नस्य कर्मणः फलसंबंधो बोध्यत इति फलवाक्यम् इदम्। प्राप्तं कर्माश्रित्य फलाय गुणविधौ फलाय गुणवाक्यं यथा दधनेन्द्रियकामस्य जुहुयात् इति। अत्राग्निहोत्रवाक्योत्पन्न होमम् आश्रित्येन्द्रिय फलाय दधिरूपो गुणो विधीयते होमाश्रितेन दधनेन्द्रियरूपं फलं भाव्येत इति। होमाश्रितेन होमकारणीभूतेनेति अर्थः। अयम् एव गुणफल विधिर गुणकाम विधिर इति चोच्यते। द्रव्यदेवतादिगुणविशिष्ट कर्म विधायकं वाक्यं सगुण कर्मोत्पत्तिवाक्यं यथा सोमेन यजेत इति। अत्र सोमलता विशिष्टो यागो विधीयते। विशिष्ट विधावपि विशेषणस्यार्थाद् विधि। क्वचित् कर्मोत्पत्तिवाक्यम् एव फलसंबंधबोधकमपि भवति यथा उद्भिदा यजेत पशुकामः इति। अत्रोद्भिन्नाम को यागो वाक्यांतराविहित एव पशुकामस्य पशुफलाय विधीयत इत्येकम् एवेदं वाक्यं फलसाधनयाग विधायकम्। प्रधान विधिर एवांग विधिभिर एक वाक्यत्या महावाक्यताम् आपन्नः सन् सर्वांग विशिष्ट प्रधान प्रयोग विधायकत्वात् प्रयोग विधिर इत्युच्यते यथा अग्निहोत्रं जुहुयात् स्वर्गकामः इति। अत्र अग्निहोत्र होमेन स्वर्गं भाव्येत इत्यर्थः प्रतीयते। भाव्येद उत्पाद्येद इति यावत्। अत्र कथम अनेन होमेन स्वर्गं कुर्यात् इति कथम भावाकांक्षा जायते। यथा कुठारेण द्वैधी भावं कुर्यात् ते उक्ते भवत्य आकांक्षा कथम अनेन द्वैधी भावं कुर्यात् इति। तत्र उद्यमन्निपातनादिसहायेन इति गमयते। तद्वद् अत्रापि अग्निं प्रणयति अग्निषु समिध आद्धाति इत्याद्यंग विधिविहित प्रणयन समिदाधानायत्न शोधनादिकांगक्लाप जनितोपकार सहितेनाग्निहोत्र होमेन स्वर्गं कुर्याद् इति प्रकरण कल्पितेन महावाक्येन स्वर्गाय सांगाग्निहोत्र प्रयोगो विधीयत इति एतादृशः प्रयोग विधियः। अंगजातम् एव इत्थं भाव इति कर्तव्यतेति चोच्यते। अत्राग्निहोत्र होमः प्रधानम् प्रणयनादिकं सर्वम् अंगम्। पूर्वपक्षः ननु इदम् अनुपन्नम् आशुतर्विनाशिना कर्मणा कालांतर भाविस्वर्गादिफलसाधनत्वानुपत्तेर इति चेत्। उत्तरपक्षः मैवम्। विहित निषिद्ध कर्मणा तत्तद्वाक्यैस्तत्तत्फलसाधनत्वे वगत आशुतर्विनाशिना कर्मणा कालांतर भाविफलसाधनत्वोत्पत्त्यर्थम् अंतरा पुण्यपापरूपम् अपूर्वं कल्प्यते। ततश्च यागादेर अपूर्वद्वारा स्वर्गसाधनत्वं न साक्षात्। तद एव फलापूर्वम्।
तत्कर्णत्वञ्च प्राचोदीच्याङ्ग विशिष्टस्य प्रधानस्य भवति न प्रधानमात्रस्य प्रधानमात्राद् एव फलापूर्वजन्ये फलस्यापि तत् एव सिद्धेर अंगानाम् अनर्थक्यापत्तेः। पू ननु सर्वांग विशिष्टस्य प्रधानस्यापूर्वजनकत्वम् उक्तम् तच्च आशुतर्विनाशिनः प्रधानस्य अंगसाहित्याभावात् न संभवतीति चेत् उक् न प्रधानकर्मणः स्वरूपेण अंगसाहित्याभावे अपि उत्पत्त्यपूर्वद्वारा साहित्यसंभवात् प्रधानस्य सर्वांगसाहित्यसिद्ध्यर्थं प्रधानकर्म परमापूर्वयोः मध्ये प्रधानमात्रजन्यम् उत्पत्तिनामकं किञ्चित् अपूर्वम् अस्तीति अंगीकारात्। एवं अंगानाम् अपि परस्परसहितानाम् एव प्रधानोपकारकत्वात् तेषां स्वरूपेण साहित्याभावात् तत्तदुत्पत्त्यपूर्वद्वारा साहित्यं बोध्यम्। अंगाना प्रधानोपकारकत्वं नाम प्रधानस्य फलापूर्वजन्य सामर्थ्योन्मुखीकरणम् ये दर्शपूर्णमास्योः तु विशेषः यत् आग्नेयः अष्टाक्पालः अमावास्यायां च पौर्णमास्यां च अच्युतो भवति इति आग्नेयागः विहितः। ताभ्याम् एतम् अग्निशोमीयम् एकादशकपालं पूर्णमासे प्रायच्छत् इति अग्निशोमीयागः विहितः। उपांशुयाजम् अंतरा यजति इति उपांशुयागः तो अब्रूताम् अग्निशोमाव आज्यस्यैव नाव उपांशु पौर्णमास्यां यजन् इति वाक्यात् पौर्णमास्यां विहितः। एतानि पौर्णमास्यां प्रधानानि येषाम् आग्नेयाग्निशोमीयोपांशुयागाना तत्तद्वाक्यावगत पौर्णमासी कालसंबन्धन निमित्तीकृत्य यः एवं विद्वान् पौर्णमासी यजते इति विद्वद्वाक्ये पौर्णमासीपदेनैकवचनान्तेन समुदायरूपेण अनुवादः। तेन वेदे यत्र यत्र पौर्णमासी शब्दः तत्र तत्र आग्नेयादिसमुदायोपस्थितिः। पू ननु यद् आग्नेयः इति वाक्ये यागवाचकपदस्याश्रवणात् कथं यागविधायकत्वम् इति चेत् उपनैवम् अग्निर्देवतास्य पुरोडाशस्य इति अर्थे विहित देवतातद्धितान्त आग्नेय शब्दः तस्य पुरोडाशब्दसामानाधिकरण्याद् द्रव्यदेवता संबंधो वगतः। स यागम् अंतरा न संभवति द्रव्यदेवता संबंधस्य यागाद् अन्यत्र क्रियायाम् असंभवात् इति यागक्रियायाम् एव संबंधो वाच्यः देवतोद्देशेन द्रव्यत्यागस्य यागरूपत्वांगीकारात्। आथ श्रुतद्रव्यदेवता संबंधानुमितो यागो यजेतेति कल्पितेन पदेन विधीयते भाव्येत इति। एवं यत्र यत्र द्रव्यदेवता संबंधमात्रं श्रूयते सौर्यं चरु निर्वपेत इत्यादौ तत्र सूर्यदेवतादिसंबंधानुमितो यागो विधीयत इति न कश्चित् दोषः। पूत ननुपांशुयागवाक्ये यजयः श्रवणेऽपि विधिप्रत्ययलिङ्गादेर अभावात् कथं विधायकत्वम् इति चेत् उद्नैवम् यस्तीत्यस्य यजेतेति विपरिणामेन विधायकत्वसंभवात्। एवं व्रीहीन् प्रोक्षति समिधो यजति इत्यादाव अपि विपरिणामो बोध्यः। केचित्तु यस्तीत्यस्य पंचमलकारत्वांगीकाराद् विधायकत्वसंभव इत आहुः। तथा ऐन्द्रन् दध्य अमावास्यायाम् ऐन्द्रन् पयोमावास्यायाम् इति वाक्यविहितौ सानायाग। यद् आग्नेयः इति वाक्यविहिताग्नेयश्च अमावास्यायां प्रधानानि। एषा त्रयाणाम् य एवं विद्वान् अमावास्यां यजते इति वाक्ये अमावास्याम् इति नाम्ना द्वितीयैकवचनान्तेन समुदायरूपेण अनुवादः। आथ वेदे यत्र दर्शशब्दः अमावास्या शब्दो वा श्रुतः तत्र यागसमुदायस्य उपस्थितिर्भवति। त्रिकस्य त्रिकस्य अमावास्या पौर्णमासी शब्दाभ्यां समुदायरूपेण विद्वद्वाक्ये अनुवादस्य प्रयोजनं तु दर्शपूर्णमासाभ्यां स्वर्गकामो यजेत इत्यादौ द्विवचनोपत्तिर्भवति। अन्यथा षणाम् आग्नेयादियागाना बहुत्वेन दर्शपूर्णमासैर् इति बहुवचनं स्यात्। मानान्तरेण प्राप्तार्थस्य पुनः श्रवणम् अनुवादः। तथा फलवदाग्नेयादिसन्निधौ आम्नातानि प्रयाजाज्यभागानुयाजादीनि शशना यागानाम् अंगभूतानि। एवं स्थिते दर्शपूर्णमासाभ्यां स्वर्गकामो यजेत इत्यस्यायम् अर्थः दर्शपूर्णमासाभ्यां समुदायाभ्यां परस्परसहिताभ्यां स्वर्गापूर्वं कुर्यात् इति। तत्र कथं कालद्वयवर्तिनोः समुदायोः परस्परसाहित्यम् इत्याकाङ्क्षायां स्वरूपेण साहित्याभावेऽपि त्रिकात् त्रिकाद् एकैकं पूर्वं जायते तद्वारा द्वयोः समुदायोः साहित्यम् उच्यते। एकैकत्रिकस्यापि त्रिकापूर्वजनकत्वं कथम् इत्याकाङ्क्षायां त्रिकस्य समुदायापूर्वजनकत्वम् उच्यते। एकैकस्य त्रिकस्य सर्वाङ्गसाहित्यं स्वरूपेण न संभवतीति त्रिभिर्यागैस्त्रीणि उत्पत्त्यपूर्वाणि जायन्ते तद्वारा च सर्वाङ्गसाहित्यम्। अंगानाम् अपि प्रयाजादीना स्वरूपेण प्रधान साहित्याभावात् तत्तदुत्पत्त्यपूर्वद्वारा साहित्यवाच्यम्।
तथा च प्रधानजन्योत्पत्त्यपूर्वाणा प्रयाजादिजन्योत्पत्त्यपूर्वः साहित्यं यद् अस्ति तद् एव प्रधानानाम् अंगविशिष्टत्वरूपं सांगत्वम्। एवं च पौर्णमास्याम् आग्नेयादिजन्यैस्त्रिभिरपूर्वैः प्रयाजादिजन्योत्पत्त्यपूर्वश्च वै समुदायापूर्वम् एकं जन्यते। तथा दर्शेप्य आग्नेयेन्द्रद्वैजन्यैस्त्रिभिरपूर्वैरङ्गोत्पत्त्यपूर्वश्च वैरेकं त्रिकापूर्वम् जन्यते। ताभ्यां त्रिकापूर्वाभ्याम् आग्नेयाद्युत्पत्त्यपूर्वतृतीयद्वैजन्याभ्यां फलजनकीभूतं महापूर्वं फलापूर्वनामकं जन्यते ततश्च फलम् इति। तथा च सर्वांगोपकृताभ्यां दर्शपूर्णमासाभ्याम् अपूर्वद्वारा स्वर्गण कुर्यात् इति फलापूर्वनिष्पत्तये सांगप्रधानकर्तव्यताबोधको विधि प्रयोग विधिर इति सिद्धम्। एवं स्थिते दर्शपूर्णमासाभ्यां स्वर्गकामो यजेत इत्यस्यायम् अर्थः दर्शपूर्णमासाभ्यां समुदायाभ्यां परस्परसहिताभ्यां स्वर्गापूर्वं कुर्यात् इति। तत्र कथं कालद्वयवर्तिनोः समुदायोः परस्पर साहित्यम् इत्याकांक्षायां स्वरूपेण साहित्याभावेऽपि त्रिकाद् एकैकम् अपूर्वं जायते तद्द्वारा द्वयोः समुदायोः साहित्यम् उच्यते। एकैकत्रिकस्यापि त्रिकापूर्वजनकत्वं कथम् इत्याकांक्षायां त्रिकस्य समुदायापूर्वजनकत्वम् उच्यते। एकैकस्य त्रिकस्य सर्वांगसाहित्यं स्वरूपेण न संभवतीति त्रिभिर्यागैस्त्रीन् उत्पत्त्यपूर्वाणि जायन्ते तद्द्वारा च सर्वांगसाहित्यम्। अंगानाम् अपि प्रयाजादीना स्वरूपेण प्रधान साहित्याभावात् तत्तदुत्पत्त्यपूर्वद्वारा साहित्यवाच्यम्। तथा च प्रधानजन्योत्पत्त्यपूर्वाणा प्रयाजादिजन्योत्पत्त्यपूर्वैः साहित्यं यद् अस्ति तद् एव प्रधानानाम् अंगविशिष्टत्वरूपं सांगत्वम्। एवं च पौर्णमास्याम् आग्नेयादिजन्यैस्त्रिभिरपूर्वैः प्रयाजादिजन्योत्पत्त्यपूर्वश्च वै समुदायापूर्वम् एकं जन्यते। तथा दर्शेप्य आग्नेयेन्द्रद्वैजन्यैस्त्रिभिरपूर्वैरङ्गोत्पत्त्यपूर्वश्च वैरेकं त्रिकापूर्वं जन्यते। ताभ्यां त्रिकापूर्वाभ्याम् आग्नेयाद्युत्पत्त्यपूर्वतृतीयद्वैजन्याभ्यां फलजनकीभूतं महापूर्व फलापूर्वनामकं जन्यते ततश्च फलम् इति। तथा च सर्वांगोपकृताभ्यां दर्शपूर्णमासाभ्याम् अपूर्वद्वारा स्वर्गण कुर्यात् इति फलापूर्वनिष्पत्तये सांगप्रधानकर्तव्यताबोधको विधि प्रयोग विधिर इति सिद्धम्। पुनरपि विधिस्त्रिविधः अपूर्वविधिर्नियमविधिः परिसंख्याविधिश्चेति। तत्र यो विधिर अत्यंता प्राप्तम् अर्थं प्राप्यति सो पूर्वविधिः यथा दर्शपूर्णमासप्रकरणे व्रीहीन् प्रोक्षति इति। एतद्विध्यभावे दर्शपूर्णमासीयव्रीहिषु प्रोक्षण कथमपि न प्राप्नोति। एतद्विधिसत्त्वे तु तत्सम्बन्धिव्रीहिषु प्रोक्षण प्राप्नोति एव इति अत्यंता प्राप्त प्रोक्षण प्रापकत्वाद् अयम् अपूर्वविधिः। यस्तु विकल्पेन प्राप्तमर्थ नियमेन व्यवस्थाप्यति स नियमविधिः। यथा तत्रैव व्रीहीन् वहन्ति इति। यदि नियमविधिर्य न स्यात् तर्हि दर्शपूर्णमास्योः व्रीहिषु उत्पत्तिवाक्येन पुरोडाशार्थं तण्डुलनिष्पादनोपयुक्ततुष्विमोक्षणकार्यं कुर्वन् अवहनन्वत् कदाचित् नखैः विदलनमपि प्राप्नुयात्। तस्मिन् पक्षे अवन्नस्य प्राप्तिर्नास्ति कार्यस्यान्यथापि सिद्धेः अवहन्नस्य पाक्षिकी प्राप्तिः स्यात्। अस्मिन् विधौ तु अवहन्नेनैव वैतुष्यं कार्यम् इति नियमस्य विद्यमानत्वात् विदलनं सर्वथा निवर्तते इत्ययः नियमविधिः। नखैः विदलनेनापि तुष्विमोक्षणस्य संभवात् अवहननियमो व्यर्थः प्रयोजनाभावात् इति न वाच्यम्। यतः अवघातेनैव तुष्विमोक्षणे क्रियमाणे किञ्चित् अदृष्टं जन्यते इति नियमस्वीकारात् नियमेन दृष्टकार्यालाभेऽपि अदृष्टमुत्पद्यते। तच्चापूर्वं यागोत्पत्त्यपूर्वेण फलापूर्वे उपयुज्यते। तेन नियमजन्यापूर्वाभावे फलजनकम् अपूर्वम् एव नोत्पद्यते इति विचारान् नियमजन्यापूर्वस्य वैर्थ्यं नास्ति। एवं सोमादिनियम विषयेऽपि ज्ञातव्यम्। द्वयोः समुच्चित्य प्राप्तौ इतरनिवृत्तिफलको विधि परिसंख्याविधिः। यथा चयन प्रकरणे इमाम् अग्रिभ्नन् रशनाम् ऋतस्य इत्यश्वाभिधानीम् आदत्ते इत्यश्वर्षनाग्रहणागत्वेन मंत्रविधिः। एतद्विध्यभावे हि रशनाग्रहण प्रकाशको मंत्रः रशनादान प्रकाशन सामर्थ्य रूपात् लिंगात् अश्वर्षनादान एव गर्दभर्षनादानेऽपि नियमेन प्राप्नुयात्। सत्यस्मिन् विधौ अनेन मंत्रेणाश्वर्षनामेवाददीत् न तु गर्दभर्षना। सा तु तूष्णीमेव ग्राह्या इति गर्दभर्षणायां मंत्रनिवृत्तिर्भवति इति द्वयोः समुच्चित्य प्राप्तौ इतरनिवृत्तिफलकत्वाद्यं परिसंख्याविधिः। एवं पंचपञ्चनखा भक्ष्याः इत्यादावपि बोध्यम्। पूर्वं दर्शपूर्णमासाङ्गत्वं प्रयाजादीनाम् उक्तम्। तत्राङ्गत्वबोधकप्रमाणानि श्रुतिः लिंगम् वाक्यम् प्रकरणम् स्थानम् समाख्या भेदेन षट्।
तत्र दधना जुहुयात् इति अत्राग्निहोत्रवाक्यप्राप्तं होमं जुहुयात् इति अनेनोद्दिश्य तत्कर्णत्वेन तृतीया श्रुत्या दधि विधीयत इति श्रुत्या दधनोङ्गत्वम्। लिङ्गण नाम सामर्थ्यम् तच्च द्विविधम् अर्थक्तं शब्दक्तं चेति। आद्य यथा स्रुवेणावद्यति इति अवदान सामान्यशेषत्वावगमेऽपि स्रुवस्य सामर्थ्यरूपाल्लिङ्गाद् स्रुवेण पुरोडाशाद्यवदानस्य कर्तुम् अशक्यत्वात्। शब्दक्तं तु लिङ्गम् अर्थप्रकाशन सामर्थ्यम् यथा अग्नेयत्वा जुष्ट निर्वपामि इति मंत्रस्य निर्वापप्रकाशन सामर्थ्यरूपाल् लिङ्गान् निर्वापाङ्गत्वम्। यस्य मंत्रस्य यत् प्रकाशन सामर्थ्यम् तस्य तदङ्गत्वम्। पदान्तरसंभिव्याहारो वाक्यम् यथा इषेत्वेति छिनत्ति इति अत्र छेदनाङ्गत्वेन इषेत्वा इति मंत्रो वाक्येन विधीयते। यद्वा अग्नेयजुष्टम् इति अत्रैव अग्नेयजुष्टम् इत्यादिपदानात् निर्वपामि इति अनेनैकवाक्यतापन्नत्वान् निर्वापाङ्गत्वम्। प्रकरण नाम परस्पराकांक्षा यथा दर्शपूर्णमासाभ्यां स्वर्गकामो यजेत इति अत्र दर्शपूर्णमासाभ्यां स्वर्गापूर्वं कुर्यात् इति उक्ते भवति आकांक्षा कथम आभ्यां स्वर्गापूर्वं कर्तव्यम् इति। तथा फलवदाग्नेयादिसन्निधौ समिधो यजति तनून्पातं यजति आज्यभागो यजति इत्यादिभ्यः प्रयाजादयः फलरहिताः श्रुताः। तेषां स्ववाक्येषु फलाश्रवणात् भवति प्रयोजनाकांक्षा किम् एतेषां प्रयोजनम् इति। ततश्च प्रयाजादीना प्रयोजनाकांक्षाया दर्शपौर्णमास्योः कथम भावाकांक्षाया परस्पराकांक्षालक्षणेन प्रकरणेन प्रयाजादीना सर्वेषां दर्शपौर्णमासाङ्गत्वं निश्चीयते। स्थान नाम सन्निधिः यथा सानायपात्रसन्निधौ शुन्धध्वम् इति मन्त्रस्य पाठात् सन्निधानात् सानायपात्रप्रोक्षणाङ्गत्वम्। समाख्या संज्ञा यथा अध्वर्युकाण्ड प्रतिपादिते कर्मजाते आध्वर्यवसम आख्यावशात् अध्वर्योः कर्तृत्वेनाङ्गत्वम्। तथा ऐन्द्राग्नम् एकादशकपालन निर्वपेत प्रजाकामः इत्यादिषु कामेष्टिस्माख्यातेषु ऐन्द्राग्नादियागेषु कामेष्टिया ज्यानुवाक्याकाण्डस्माख्यावशात् उभावाम इंद्राग्नि इत्यादीना याज्यानुवाक्यात्वेन विनियोगः। विनियोगो नाम अंगत्वेनान्वयः। श्रुत्यादीनाम् एकत्र समावेशे पूर्वपूर्वस्य प्राबल्यम् उत्तरोत्तरस्य दौर्बल्यम्। यथा कदाचन स्तरीर असि इति ऐन्द्रियागार्हपत्यम् उपतिष्ठते इति अग्निहोत्र प्रकरणे श्रूयते। तत्र मंत्रसेन्द्र प्रकाशन सामर्थ्य रूपात् लिंगात् इंद्रोपस्थानांगत्वे प्राप्ते ऐन्द्रिया इति तृतीया श्रुत्या गार्हपत्यम् इति द्वितीया श्रुत्या च गार्हपत्योपस्थानांगत्वेन विधानात् लैंगिक इंद्रोपस्थाने विनियोगो बाध्यते। श्रुतिर्हि स्वतो विनियोजिका। लिंगणत्व इंद्र प्रकाशन सामर्थ्यम आलोच्य ऐन्द्रियेन्द्रम उपतिष्ठते इति श्रुतिकल्पनाद्वारा विनियोजकम इति वाच्यम्। तच्चात्र न संभवति। यत्र श्रुतिविनियोगो नास्ति अग्नेय जुष्ट निर्वपामि इत्यादौ तत्र मंत्रस्य निर्वाप प्रकाशन सामर्थ्यम आलोच्य अनेन मंत्रेण निर्वापण कुर्यात् इति श्रुतिकल्पनाद्वारा लिंगण विनियोजकः भवत्येव श्रुतिकल्पना प्रतिबंधका भावात्। तथा स्योनते सदन कृणोमि तस्मिन् सीद इति अत्र तस्मिन् इति तच्छब्दस्य पूर्ववाक्यार्थ सापेक्षतयैकवाक्यत्वभानात् वाक्यप्रमाणेन द्वयोर एक मंत्रत्वं भाति। लिंगेन तु भिन्न मंत्रत्वं भाति आद्यस्य सदन प्रकाशन सामर्थ्यात् तस्मिन् सीद इति अस्य साधन प्रकाशकत्वात्। तत्र वाक्यापेक्षया लिंगस्य प्राबल्याद् वाक्यं बाधित्वा लिंगेन स्योनते इति अस्य सदनाङ्गत्वं तस्मिन् सीद इति अस्य साधनाङ्गत्वम् इति निर्णयः। स्योनते इति अस्य तस्मिन् सीद इति अनेनैकवाक्यत्वबलाद् यथा कथञ्चित् साधन सामर्थ्य रूपण लिंगण कल्पयित्वा अनेन विशिष्ट मंत्रेण साधनं कुर्यात् इति श्रुतिः कल्पनीया। सदन प्रकाशनरूप प्रत्यक्ष लिंगेन कल्पित्या स्योनते इत्यनेन सदन कुर्यादिति श्रुत्या स्योनते इत्यस्य शीघ्रं सदने विनियोगे सति तेनैव मंत्रस्य नैराकांक्षयाद् वाक्यप्रमाणाल् लिंगण कल्पयित्वा श्रुतिकल्पना प्रतिबध्यते विलंबितत्वात् इति लिंगेन वाक्यस्य बाधः। एवं वाक्येन प्रकरणस्य प्रकरणात् क्रमस्य क्रमात् समाख्याया बाधो वेदितव्यः। तथा श्रुत्या वाक्यादेर्पि बाधः। तद एवं अंगताबोधक प्रमाणानि श्रुत्यादीनि निरूपितानि। तच्चाङ्गत्वं शेषत्वं पारार्थ्यम् इति यावत्। परोद्देशेन प्रवृत्तकृतिव्याप्यत्वं पारार्थ्यम्। प्रयाजादीना दर्शपूर्णमासोद्देशेन प्रवृत्त पुरुषकृतिव्याप्यत्वाल् लक्षण संगतिः। दर्शादेह प्रयाजाद्युद्देशेन प्रवृत्तकरितविष्यत्वाभावान् नातिव्याप्तिः केवल प्रयाजान् उद्दिश्य कस्यचिद् अपि पुरुषस्या प्रवृत्तेः। तानि अंगानि द्विविधानि सन्निपत्योपकारकाणि आरादुपकारकाणि चेति।
यानि अंगानि साक्षात् परंपरया वा प्रधान्याग शरीरं निष्पाद्य तद्वारा तदुत्पत्त्य पूर्वोपयोगिनी तानि सन्निपत्योपकारकाणि यथा व्रीह्यादिद्रव्याणि तत्संयुक्तावहन् प्रोक्षणादीनि अग्न्यादिदेवता तत्संयुक्तया ज्ञानुवाक्यावचनादीनि च अत्र प्रोक्षणादेर्व्रीहिक्तातिशद्वारा अवहन्नादेस्तुष्विमुखादिरूपदरिष्टद्वारा व्रीह्यादीना पिष्टद्वारा पुरोडाशनिष्पादकत्वं तद्वारा यागशरीरतदुत्पत्त्य पूर्वहेतुत्वं च याज्ञानुवाक्यादेर्देवता संस्कारद्वारा देवतायाश्च साक्षाद् यागशरीरनिर्वर्तकत्वं तद्वारा तदुत्पत्त्य पूर्वोपयोगित्वं च यागस्य देवतोद्देशेन्द्रव्यत्यागरूपत्वात् द्रव्यदेवतेहि यागस्वरूपम् इति सिद्धान्ताश्च एतानि एव साम्वायिकानीति उच्यन्ते। आत्मसंवेता पूर्वजनकान्यारादुपकारकाणि यथा प्रयाजाज्यभागनुयाजादीनि एतानि द्रव्यक्तं देवतागतं वा संस्कारं न जनयन्ति किन्तु आत्मक्तं अदृष्टं जनयन्तीति आरादुपकारकाणि। तत्र सामान्यतः कर्म द्विविधम् अर्थकर्म गुणकर्म चेति। तत्रात्मकता पूर्वजनकं कर्मार्थकर्म यथा अग्निहोत्रदर्शपूर्णमास प्रयाजादिकम् गुणकर्म संस्कारजनकम् तच्च द्विविधम् उपयुक्त संस्कारकम् उपयोक्ष्यमाण संस्कारकं चेति। तत्रोपयुक्त संस्कारकं प्रतिपत्तिकर्म उपयुक्तस्याकीर्णकृस्य द्रव्यस्य विहितदेशे प्रक्षेपः प्रतिपत्तिर् इति लक्षणात् यथा इडाभक्षण कृष्णविषाणाप्राश्नचतुर्वत्तहोमादिकम् पु ननु इडाभक्षणस्य प्रतिपत्तित्वं युक्तम् होमस्य तु यागोपयुक्तद्रव्यसंस्कारकत्वाभावात् कथं प्रतिपत्तिमत्वं होमस्य यागस्मानकालीनत्वेन होमसंकार्यस्य चतुर्वत्तादेः उपयुक्तत्वाभावात् इति चेत् अत्राहुः उपयुक्त संस्कार मात्रं प्रतिपत्तियः न तु प्रधान्यागोपयोगित्वम्। तथा सती पशोर्विशस्नानन्तरं वपाहृदयाद्युद्धरणकालकर्तव्यलोहितष्करिन्निरसनस्य प्रतिपत्तित्वाभावप्रसंगात् यागोपयुक्तद्रव्यप्रक्षेपरूपत्वाभावात् तथा कृष्णविषाणाप्राशंस्यापि प्रतिपत्तिमत्वं न स्यात् यागाङ्गभूतकण्डूनोपयुक्तत्वेऽपि यागोपयुक्तत्वाभावात्। अतो यत्र क्वचनोपयोगमात्रं विवक्षितम् यत्र क्वचिद् उपयोगस्त्व अत्राप्य अस्ति वपाहृदयाद्युद्धरणेनोपयुक्तस्य पशोः सम्बन्धिनःഷ്करिल्लोहितस्याकीर्णकरस्य प्रतिपत्त्यपेक्षत्वात् एवं यथा कथञ्चिद् उपयोगो होमस्थलेऽप्य अस्ति तथा हि प्रतिपत्तिस्त्रिधा प्रधानोत्तरकाला प्रधान समकाला प्रधान पूर्वकाला चेति। तत्राद्या इडाभक्षणादिका द्वितीया होमादिका तथा हि दर्शपूर्णमास प्रकरणे श्रूयते सकृदुपस्त्रीणाति द्विर्विशो वद्यति सकृद्भिघार्यति चतुर्वत्तं जुहोति इति। तत्र चतुर्वत्तवाक्ये होमानुवादेन चतुर्वत्तद्रव्येण तत्साधनत्वेन न विधीयते होमस्याप्राप्तत्वेनानुवादासंभवात् न च यदाग्नेयवाक्याद्धोमप्राप्तिः तद्वाक्यस्य यागविधायकत्वात् न च यागहोम्योर्भेदः इति वाच्यम् देवतोद्देशेन्द्रव्यत्यागस्य यागशब्दार्थत्वात् प्रक्षेपविशिष्टस्य यागस्य होमशब्दार्थत्वात् तत्राग्नेयचोदन्या यागस्य प्राप्तत्वेऽपि प्रक्षेपस्य शक्त्या प्राप्तत्वेनानुवादासंभवात् किन्तूपस्तरणद्विर्वदानभिघारणवाक्यः प्राप्तं चतुर्वत्तमुद्दिश्य तत्संस्कारत्वेन प्रक्षेपः जुहोति इत्यनेन विधीयते। स च संस्कारः प्रतिपत्तिरूप एव अग्नेयजुष्टम्भिघार्यामि यथा कथञ्चिदु उपयुक्तस्य पुरोडाशस्य प्रतिपत्त्यपेक्षया तद्वैव्यवदानकर्मक प्रक्षेपस्य प्रतिपत्तिकर्मत्वौचित्यात् स च संस्कारः प्रधानसमकालः। होमो हि वषट्कृते जुहोति इति विधानाद् वषट्कारोत्तरक्षणे ध्वर्युणा कर्तव्यः यागोऽपि तस्मिन्नेव क्षणे यागस्य स्मरणार्थेन वषट्कारेण स्मारितः सन् यजमानेनानुष्ठेय इति तयोर्योगपद्यसंभवात्। तदिदं सर्वप्रदानाधिकरणवार्तिके जसु 3.4.14.37 स्थितम्। प्रधान पूर्वकाला प्रतिपत्तिर्यथा शकृत् संप्रविध्यति लोहित निरस्यति इति शकृत् संप्रवेधन लोहित निरसने इदम्पि पशावनालम्भाल्लोहित शकृतोर्कर्मत्वम् इत्यधिकरणे जसु 4.1.12.27 स्थितम्। उपयोक्ष्यमाण संस्कारोऽप्यनेकविधः साक्षाद्विनियुक्त संस्कारः साक्षाद्विनियुक्तस्य यदुपकारकं तत्संस्कारः विनियोक्ष्यमाण संस्कारश्चेति। तत्राद्यो यथा व्रीहीन् अवहन्ति इत्यादयः व्रीहिभिर्यजेत इत्यादि वाक्यविनियुक्त व्रीहीणां वहन्न संस्कारः। द्वितीयो यथा वत्सम् आल्भेत इति दोहाङ्गत्वेन साक्षाद्विनियुक्तस्य गोद्रव्यस्योपकारको यो वत्सः तत्संस्कारकमिदमालम्भनम्। तृतीयो यथा तप्ते पयसि दध्य आन्यति इति अत्र सा वैश्वदेव्य आमिक्षा इति वाक्येन तच्छब्देन निर्दिश्य वैश्वदेव्यागाङ्गत्वेन विनियोक्ष्यमाण यत्पयः
तत्संस्कारकत्वाद् विनियोक्ष्यमाण संस्कारकं दध्यान्यनम् त्यागांशे दृष्टार्थश्च अत्र तत्संस्कार्याग्निशोमदेवताया वपायाग उपयुक्तत्वात् हृद्याद्यन्त्यागेषु उपयोक्ष्यमाणत्वाच्च स्विष्टकृद्यागो द्रव्यांशे देवतांशे चोपयुक्त संस्कारार्थः त्यागांशे दृष्टार्थश्च सूक्तवाक् साधनकं प्रहरणम् अपि तथैव उत्तम प्रयाजो यक्ष्यमाण देवता संस्कारत्वात् तदंश उपयोक्ष्यमाण संस्कारः इतरांशे अदृष्टार्थः हृद्यादिर्वीर्यागात् पूर्वं क्रियमाणो वसाहोमोऽपि वसांशे प्रतिपत्तियः इतरांशे अदृष्टार्थ इत्याद्यूह्यम् केचित् तूपयोक्ष्यमाण संस्कार भिन्न संस्कार कर्मत्वं प्रतिपत्ति कर्मत्वं चतुर्वत्तद्रव्यस्य होमेन भस्मीभूतस्य होम उपयोक्ष्यमाणत्वाभावात् तद्भिन्नत्वं होमे स्थिति लक्षण संगतिर इत आहुः मतांतरेण प्रतिपत्ति लक्षणम् केचित्तु उपयोक्ष्यमाण संस्कार भिन्न संस्कार कर्मत्वं प्रतिपत्ति कर्मत्वं चतुर अवत्त द्रव्यस्य होमेन भस्मीभूतस्य होम उपयोक्ष्यमाणत्वाभावात् तद्भिन्नत्वं होमे स्थिति लक्षण संगतिर इत आहुः अर्थगुणकर्मणोः प्रधानम् अत्रायं विशेषः अर्थकर्मणि द्रव्यापेक्षया कर्मणः प्राधान्यं कर्मणि द्रव्यस्य गुणत्वम् यथाग्निहोत्रादौ द्रव्यादेर गुणत्वम् गुणकर्मणि द्रव्यस्य प्राधान्यं द्रव्ये च कर्मणो गुणत्वम् व्रीहिं प्रोक्षति अवहन्ति इत्यादौ द्वितीया व्रीहिना क्रियासाध्यत्वप्रतीतेः क्रियापेक्षया द्रव्यस्य प्राधान्यं प्रोक्षणादिक्रियायास्तत्पेक्षया गुणत्वम् इति गुणकर्म चतुर्विधम पुनरअपि गुणकर्म चतुर्विधम उत्पत्त्याप्तिविकरिति संस्करिति भेदात् उत्पत्ति संस्कारः तत्रोत्पत्ति संस्कारो यथा अग्नीन आद्धीत इति मंत्रविशेषैः संभारेषु निधापिता अप्य आहवनीयादय उत्पद्यन्त इति आहवनीयाद्युत्पत्ति हेतुभूत संस्कार जनकत्वाद आधानस्योत्पत्ति संस्कारत्वम् आप्ति संस्कारो यथा स्वाध्यायो ध्येतव्यः इति अध्ययनेन स्वाध्याय आप्यत इति आप्ति संस्कारो यम् विकृतिर्यथा व्रीहीन अवहन्ति इति व्रीहित्वैतुष्यरूप विकरिति जनकत्वाद अवहन्नम विकृति संस्कारः संस्कृतिर्यथा व्रीहीन प्रोक्षति इति अत्र प्रोक्षणस्य व्रीहिक्तातिशयरूप संस्करिति जनकत्वात् संस्कृतिरूप गुणकर्मत्वम् अत्राधानम् अध्ययनं च स्वतन्त्रं गुणकर्म न तु कृत्वङ्गम् प्रोक्षणादिकं सर्वं कृत्वङ्ग गुणकर्मेति ध्येयम् अर्थकर्म त्रिविधम नित्य नैमित्तिक काम्य भेदात् नित्यं तत्र यावज्जीवम् अग्निहोत्रं जुहोति सायं जुहोति प्रातर् जुहोति इति जीवता पुरुषेण सायं प्रातः कालयोः नियमेन कर्तव्यत्या अवगतम् अग्निहोत्रादिकं नित्यम् नैमित्तिकम् अग्नेय पथिकृते पुरोडाशम् अष्टात्पालन निर्वपेत इति दर्शपूर्णमासातिपत्ति निमित्तक पथिकृष्ट्यादिकं नैमित्तिकम् नित्य नैमित्तिक्योः अकरणे प्रत्यवाय एव कृते फलं नास्तीति केचित् अन्ये तु दुरितनिवृत्त्यः फलम् अस्ति नित्यनैमित्तिकैर एव कुर्वाणो दुरितक्षयम् इत्यादिवाक्यैः प्रत्यवायनिवृत्तेः फलत्वेन श्रूयमाणत्वात् न च एवं तयोरपि काम्यत्वापत्तिः फलवत्वात् इति वाच्यम् अफलकामनापूर्वक अनुष्ठानाभावात् तत्तद्विधिवाक्ये फलकामम् उद्दिश्य तदर्थफलसाधनत्वेन विधानाभावात् च काम्यत्वानुपत्तेः काम्यं काम्यम् अपि कर्म त्रिविधम् केवलम् ऐहिक फलकम् आमुष्मिक फलकम् ऐहिकामुष्मिक फलकं चेति 3.1 केवलम् ऐहिक फलकम् तत्र आद्य यथा कारीर्यादि तत्समयवर्तिषुष्यत्सस्य संजीवन हेतु वृष्टिकामिना क्रियते न कालांतर्भाविवृष्टिकामेन जन्मांतरीयवृष्टिकामेन वा केवलामुष्मिक फलकं यथा स्वर्गाद्यर्थं दर्शपूर्णमासादिकम् स्वर्गस्य इहलोक भोग्यत्वाभावात् ऐहिकामुष्मिक साधारण फलकं यथा वायव्यं श्वेतम् आलभेत भूतिकामः इति भूत्यादिफलकम् इति अन्यत्र विस्तरः पूप ननु दर्शपूर्णमासादिकर्मणा व्रीह्यादिद्रव्याणा च प्रत्यक्षत्वेन लौकिकत्वात् कथं वेदस्यालौकिकार्थबोधकत्वम् इति चेत् उक न कर्मणा प्रत्यक्षत्वेपि तेषां स्वर्गादिफलसाधनत्वम् अप्रत्यक्षम् इति तत्फलसाधनत्या तत्कर्म कर्तव्यम् इति एवं फलसाधनत्या कर्मकर्तव्यताबोधकस्य वेदस्यालौकिकार्थबोधकत्वात् एवं व्रीह्यादीना यागादिक्रियासाधनत्वं न प्रत्यक्षवेद्यम् इति तद्बोधकस्यापि वेदवाक्यस्यालौकिकार्थबोधकत्वम् इति न दोषः इदानीं विधिवाक्यस्य विधायकत्वप्रकारः कथ्यते तत्र स्वर्गकामो यजेत इत्यत्र यजिधातोर उपरितने तप्रत्यये धर्मद्वयम् अस्ति आख्यातत्वं लिङ्त्वञ्चेति तत्र आख्यातत्वं सर्वलकारसाधारणम् तद्वच्छेदेन लिङ् प्रत्ययः पुरुषप्रवृत्तिरूपाम् आर्थभावना प्रतिपाद्यति सा चार्थभावना किं केन कथम् इति अंशत्र विशिष्टा
तथा हि यजेत इत अत्र प्रथमं प्रत्ययेन भाव्येत इति प्रतीयते। सुबन्ताभिहिताना सर्वेषां कारकाणा तिङन्तार्थक्रियान्वयने में सति तिङन्तार्थस्य प्राधान्यात् तत्र च प्रकृत्यर्थापेक्षया प्रत्ययार्थस्य प्राधान्यात् प्रथमं प्रत्ययार्थभावन्या उपस्थितिर्युक्ता। ततः करोतिस्मानार्थक भाव्यतेः सकर्मकत्वात् कि भाव्येत इति कर्मकांक्षाया भिन्नपदोपात्तोऽपि स्वर्गो भाव्यत्वेनान्वेति। भाव्यत्वेन कर्मत्वेनेति अर्थः साध्यत्वेनेति यावत् न तु समानपदोपात्तोऽपि धात्वर्थो भाव्यत्वेनान्वेति। दोहखात्मकस्य यागस्येप्सित्तमत्वरूप कर्मत्वायोग्यत्वात् स्वर्गस्यत्व आनन्दात्मकत्वेनेप्सित्तमतया कर्मत्वेनान्वययोग्यत्वात् ततश्च स्वर्गण भाव्येत इति बोधो भवति। ततः केन इति कर्णाकांक्षाया समानपदोपात्तो यागः करणत्वेनान्वेति यागेन स्वर्गण कुर्यात् इति। ततः कथं यागेन स्वर्गण कुर्यात् इति कथं भावाकांक्षायाम् अग्न्यन्वाधानावहन्नादिजन्यदरिष्टोपकारेण प्रयाजादिजनितादरिष्टोपकारेण च सहितेन यागेन स्वर्गण कुर्यात् इति अग्न्यन्वाधान प्रयाजादिकम् अंगजातम् इति कर्तव्यतात्वेनान्वेति। कथं भावाकांक्षापूर्वकत्वम् इति कर्तव्यतात्वम्। यथा ओदनकामः पचेत इत्यत्र लिंगा भावना प्रतीयते। के भाव्येत इत्याकांक्षायाम् ओदनो भाव्यत्वेनान्वेति। केन इत्याकांक्षाया पाकेनेति लभ्यते। कथम इत्याकांक्षाया त्रिन्फूत्कारसहितेनेति। ततश्च त्रिन्फूत्काराद्युपकृतेन पाकेनोदनम् भाव्येत इति वाक्यार्थः सम्पद्यते। तद्वद् वेदेपि बोध्यम्। स एव लिन् प्रत्ययो लिङ्त्वावच्छेदेन शाब्द भावना प्रेरणाख्याम् अभिधत्ते। लोकेपि गाम आनय इत्याचार्यवाक्यश्रवणानन्तरम् अयम् आचार्यो मा गवान्यने प्रेरयति इति प्रेरणाख्य व्यापारण ज्ञात्वैव शिष्यो गवान्यने प्रवर्तत इत्यन्वय व्यतिरेकाभ्यां प्रेरणाज्ञानं प्रवृत्तिकारणम्। प्रेरणाज्ञानस्य चान्वय व्यतिरेकाभ्यां लिनादिश्रवणजन्यत्वावधारणाल् लिनादेः प्रेरणाया शक्तिर्लोके गृह्यते इति वेदेपि तत्रैव शक्तिकल्पनौचित्यात्। यांस्तु विशेषः लोके गवान्यनादिप्रवृत्त्यनुकूलः प्रेरणाख्यो व्यापारः प्रयोक्तरिपुरुषगताभिप्रायविशेषः। वेदे तु प्रयोक्तृपुरुषाभावाल् लिनादिशब्दनिष्ठ एव स इत्यङ्गीक्रियते। अतएव शब्दनिष्ठ व्यापारत्वाच्छाब्दी भावनेत्युच्यते। याघोमादिविषयक प्रवृत्तिहेतुत्वात् प्रवर्तना प्रेरणेति चोच्यते। सैषा शाब्द भावनाप्यंशत्र विशिष्टा। तत्र पुरुष प्रवृत्तिरूपार्थ भावना भाव्यत्वेनान्वेति। अध्ययनावगतलिनादिकरण करणत्वेनान्वेति। अर्थवाद प्रतिपाद्य प्राशस्त्य ज्ञानम् इति कर्तव्यतात्वेनान्वेति। तत्र व्युत्पत्तिमन्तः पुरुषा अध्ययनगृहीतस्वाध्यायगतलिनादिभिः प्राशस्त्य ज्ञानश्च वैर्यगाद्यर्थन् स्वकर्तव्यत्वेन बुद्ध्वा यागादीन् अनुतिष्ठेयुः इति शाब्द भावनाबोधः। अनुतिष्ठेयुः अनुष्ठानं कुर्युः इत्यर्थः। अनुष्ठानं प्रवृत्तिः। तेन पुरुष प्रवृत्तेः शाब्द भावना भाव्यत्वम् अक्षतम्। यञ्च शाब्द भावना ज्योतिष्टोमादिप्रातिस्विक वाक्येषु स्वरूपेण प्रतीयमानापि कर्तव्यत्वेन न प्रतीयते। आर्थ भावनाया एव तेषु कर्तव्यत्वावगमात्। किन्तु स्वाध्यायो ध्येतव्यः इति वाक्य एव कर्तव्यत्वेन प्रतीयते। न च अत्रार्थ भावनाया एव विधेयत्वम् इति वाच्यम्। स्वाध्यायो ध्येतव्यः इति वाक्यस्थार्थ भावनाया एव सकलविधिसूत्रस्थ शाब्द भावनारूपत्वात्। तथा हि अधिपूर्वकात् इन अध्ययने इति धातोः कर्मणि तव्यप्रत्ययो विहितः। कर्म च स्वाध्यायः प्रधानम् तत्संस्कारकम् अध्ययन गुणकर्म व्रीहिसंस्कारक प्रोक्षणादिवत्। अध्ययनजनितग्रन्थसंस्कार विशिष्ट स्वाध्यायस्य प्रयोजनाकांक्षाया यदनुष्ठानोऽप्यज्ञादिरूपार्थ ज्ञानं तदेव दृष्टत्वात् तत्तत्कर्मानुष्ठानद्वारा स्वर्गादिरूपालौकिक श्रेयः साधनत्वाच्च प्रयोजन कर्मावबोधं विना कर्मानुष्ठानायोगा। न त्वदृष्टं प्रयोजन दृष्टफले संभवति दृष्टफलकल्पनायोगा। तथा च स्वाध्यायविधिनैव स्वाध्यायगतविधिवाक्यक्तलिनादि प्रतिपादिताः सर्वाः शाब्द भावना अंशत्र विशिष्टाः कर्तव्यत्वेन विधीयन्ते। सांगवेदाध्ययनेन व्युत्पन्नाः पुरुषा अध्ययनगृहीतस्वाध्यायगतलिनादिभिर् अर्थवादावगतप्राशस्त्यरूपाङ्गश्च वै फलवद्यागादिकर्तव्यता बुद्ध्वा यागादीन् अनुतिष्ठेयुः इति। अनुतिष्ठेयुः कुर्युर् इति अर्थः। तत्र पुरुष प्रवृत्तेर्भाव्यत्वेनान्वयाद् अध्ययनावगतलिनादेर् करणत्वेनान्वयात् प्राशस्त्य ज्ञानस्येति कर्तव्यतात्वेनान्वयात् शाब्द भावनाया अप्य अंशत्र वैशिष्ट्यम् आर्थ भावनाया इवेष्टम्। तत्र समीहितस्वर्गादिभाव्यकत्वभानम् अपि विधिवशाद् एव। प्रवर्तनाप्रो विधिर्यागादेः पुरुषार्थासाधनत्वे तत्र पुरुषं प्रवर्तयितुं न शक्नोतीति स्वभाव्य पुरुष प्रवृत्तिविषयस्य यागादेः पुरुषाभिलषितस्वर्गादिसाधनत्वम् आपाद्यति।
अन्यथा स्वस्य प्रवर्तनात्वम् एव न स्यात् प्रवृत्तिहेतु व्यापारस्यैव प्रवर्तनात्वात्। लडादिस्थले तु प्रवर्तनात्मकविधेर अभावाद् आर्थभावनायाः पुरुषार्थभाव्यत्वनियमो नास्ति। भावनात्व नाम भवितुः प्रयोजक व्यापारत्वम्। तत्रार्थभावनाया भवितुः जायमानस्य स्वर्गादेः प्रयोजक व्यापारत्वात् लक्षण संगतिः। शाब्द भावनायाम्पि पुरुष प्रवृत्तिरूपस्य भवितुः प्रयोजक व्यापारत्वात् लक्षण संगतिः। प्रश्न ननु ज्योतिष्टोमेन स्वर्गकामो यजेत इत्यत्र यागेन स्वर्गं भाव्येत इत्यर्थवर्णने ज्योतिष्टोम पदस्य कथमन्वय इति चेत् उत्तरं न भावनाकरणत्वेनाभिमतयागनामत्वेनान्वयात् ज्योतिष्टोम नाम केन यागेन इति। प्रश्न कथं तन्नामत्वम् इति चेत् उत्तरं न ज्योतिराख्यास्त्रिवरिदादिस्तोमा अस्मिन् सन्तीति व्युत्पत्त्या यागनामत्वात्। प्रश्न यागस्य त्रिवृदादिस्तोम सम्बन्धः केनावगम्यते इति चेत् उत्तरं न त्रिवृत् पंचदशः सप्तदशः स्तोमाः इति वाक्यान्तरेण एतत् शब्दार्थस्य तत्सम्बन्धावगमात्। एवं शास्त्रोक्तैः तत्प्रख्यादिभ्यः हेतुभ्यः तत्र तत्र नामत्वं बोध्यम्। शास्त्रे हि तत्प्रख्य तद्व्यपदेश यौगिक वाक्यभेदैः चतुर्भ्यः नामत्वं प्रतिपादितम्। तथा हि अग्निहोत्रं जुहोति इत्यत्राग्निहोत्र शब्देन अग्निदेवतारूपो गुणो न विधीयते। अग्निर्ज्योतिर्ज्योतिरग्निः स्वाहा इति सायं जुहोति इति वाक्यविहितेन मंत्रेण देवतायाः प्राप्तत्वात्। के त्वग्निप्रख्यापकर्ण यक्षास्त्रान्तरम् अग्निर्ज्योतिर्ज्योतिरग्निः इत्यादिकम् तेन प्राप्तम् अग्निसम्बन्धः निमित्तीकृत्य अग्नेयहोत्रण होमोऽस्मिन् इति बहुव्रीहिणा अग्निहोत्रपदस्य होमनामधेयत्वम्। न च होमस्य प्रत्ययवाच्यार्थभावनाया करणत्वात् तन्नामत्वे अग्निहोत्रेण इति तृतीया स्यात् ज्योतिष्टोमेन इतिवत् इति वाच्यम् द्वितीयाया एव लक्षण्या करणार्थकत्वात् नासाधितं करणम् इति न्यायेनासाधितस्य करणत्वायोगात्। अर्थात् प्राप्त होमगत साध्यत्वानुवादकत्वेन वा द्वितीयोपत्तेः इति तत्प्रख्यन्यायाद् अत्र नामधेयत्वम्। तथा शयनेनाभिचरण यजेत इत्यत्र शयनपदं यागनामधेयम् न तु यागाङ्गत्वेन शयनपक्षिरूपगुणविधिः यथा ह वै शयनो निपत्यादत्ते एवमेवायं द्विषन्तं भ्रातृव्यं निपत्यादत्ते यम्भिचरति शयनेन इत्युपमानोपमेय व्यपदेशानुपत्तिप्रसंगात्। शयनपक्षी यथा पक्षान्तरं निपत्यादत्ते एवमयम् अपि शयननामकः कर्मविशेषो भ्रातृव्यं शत्रुं निपत्यादत्त इति व्यपदेशः कर्मनामत्वपक्ष एव युज्यते। यागाङ्गत्या शयनपक्षविधौ तु स्वस्य स्वेनैवोपमानोपमेय भावः स्यात्। स चायुक्तः। तस्मात् शयनतुल्यताव्यपदेशात् शयनपदं कर्मनामधेयम्। ततश्च अभिचरण शत्रुवधकामः शयननामकेन यागेनाभिचारण भाव्येत इति वाक्यार्थः। प्रश्न नन्व एवं अप्यभिचारस्यापि वेदोक्तत्वात् आभिचारिके कर्मणि आस्तिकानामपि प्रवृत्तिः स्यात् इति चेत् उत्तरं न। वेदोक्तोऽप्यभिचारो वेदविहितो न भवति फलत्वात् फलं न विधेयम् किन्तु फलम् उद्दिश्य तत्साधनत्वेन कर्मैव विधेयम् इति सिद्धान्तात्। आथ अभिचारस्य अविहितत्वेन प्रत्यवायजनकत्वम्। एवं उद्भिदा यजेत पशुकामः इत्यत्र पशुरूपफलाय विधित्सितस्य यागस्य उद्भिदपदं नामधेयम् न तु यथा कथञ्चित् प्राप्तयागम् उद्दिश्य तदङ्गत्योद्भिदरूपगुणविधेः दध्यादिवद् उद्भिन्नामकस्य गुणस्या प्रसिद्धत्वात्। यागे तु उद्भिद्यते फलम् अनेन इति योग संभवाद् यागनामत्वम्। न गुणविधिः। ननु उद्भिद्यते भूमिरनेन इति योगवशेन खनित्रादाप्युद्भिदः प्रयोग संभवात् खनित्रादिगुणविधिः कि न स्यात् इति चेत् न। एतादृशस्थले गुणविधिः क्वापि वक्तुं न शक्यते। विरुद्धत्रिकद्वयस्मावेशाख्यदोषप्रसंगात्। विरुद्धत्रिकद्वयम्। तथा हि उद्भिदा यजेत पशुकामः इत्यत्र मानान्तरेणा प्राप्तस्य यागस्यानुवादासंभवात् पशुकर्मक भावनाया करणत्वेन यागो विधेयः यागेन पशून् भाव्येत इति। ततश्च यागस्य विधेयत्वम्। फलं प्रति शेषतया प्रतीयमानत्वाद् गुणत्वं शेषतया अंगत्या इत्यर्थः। फलसिद्ध्यर्थं पुंसानुष्ठीयमानत्वाद् उपादेयत्वम् इति। विधेयत्वगुणत्व उपादेयत्वात्मकम् एकन्त्रिकं यागेस्ति। तथा यागोद्देश्यनोद्भिद्गुणविधौ विधित्सित गुणापेक्षया प्राधान्यम् उद्देश्यत्वम् अनुवाद्यत्वं चेति द्वितीयन्त्रिकम्। तद एतत्त्रिकद्वयं परस्पर विरुद्धम् एकस्मिन् यागे प्रसजेत्। अतो न गुणविधिः। मत्वर्थलक्षणा।
न च सोमेन यजेत इत्यत्र विरुद्धत्रिकं विनैव सोमशब्दस्य सोमवती यागे लक्षणाम् अंगीकृत्य सोमवता यागेनष्टं भाव्येत इति सोमविशिष्ट्यागविधानाद् यथा सोमरूप गुणविधियः तद्वद् उद्भिदपदस्यापि मत्वर्थलक्षणयोद्भिद विशिष्ट्यागविधानाद् अत्रोद्भिद गुणविधियः स्यात् इति वाच्यम्। सोमादिषु गत्यन्तराभावात् मत्वर्थलक्षण्या विशिष्टविधेयः स्वीकारात् उद्भिदादिषु नामत्वेन गतेः संभवात् विशिष्टविधेयः स्वीकारायोगात् तस्मात् योगवशात् उद्भिदादीना नामत्वम्। तथा चित्रया यजेत पशुकामः इत्यत्र चित्राप्दं प्राजापत्यनामधेयम्। दधि मधुघृतम् आपो धानास्तण्डुलास् तत्संसृष्टं प्राजापत्यम् इति सामानाधिकरण्यात् यो दध्यादिद्रव्यषट्कस्य प्रजाप्तिदेवतासम्बन्धः श्रुतः तेनानुमितो यागो विधीयते। विहितस्य यागस्य फलाकांक्षायां चित्रया यजेत इति वाक्यं फलसम्बन्धविधायकम्। तत्र फलार्थत्वेन पुनर्विधियः इति तस्य प्राजापत्ययागस्य ध्यादिविचित्रद्रव्यकत्वात् चित्राप्दं कर्मनामधेयम्। न तु अग्निशोमीय पशुम् आल्भेत इति वाक्यप्राप्तपशुयागम् यजेत इत्यनूद्य चित्रत्वस्त्रीत्वरूपगुणद्वयविधानम् मानान्तर प्राप्तन् कर्मोद्दिश्य तत्रानेक गुणविधाने वाक्यभेदात् तदुक्तम् प्राप्ते कर्मणि नानेको विधातु शक्यते गुणः इति। मानांतरा प्राप्ते कर्मणि त्व अनेक देवताष्टाक्पाल पुरोडाशामावास्या पौर्णमास्याद्यनेक गुण विशिष्टो द्रव्य देवता संबंधेनानुमितो यागो विधीयत इति सिद्धान्तः। तदुक्तम अप्राप्ते तु विधीयन्ते बहवोऽपि एकयत्नतः इति। पु अथ यथा पशुना यजेत इत्यत्र मानांतर प्राप्तयागम उद्दिश्य तदंगत्या पशुना इति एक पदोपात्ताना पशुद्रव्य तद्गतलिंग संख्याना त्रयाणा वाक्यभेदं विनैव विधिर अंगीकृतः तद्वद अत्रापि एकपदोपात्त चित्रत्वस्त्रीत्व विशिष्ट क्षुद्रव्यकारकस्य विधानान् न वाक्यभेदः। अतएव तत्र विधेयस्य पशोर उपादेयत्वात् तद्गतम् एकत्वं यज्ञांगत्या विवक्षितम् इति एकेनैव पशुना यष्टव्यम्। उग्रहे सम्मार्ष्टि इत्यत्रोद्देश्यकत्वादेकत्वं विवक्षितमिति सिद्धान्तप्रवादः कथम्। कथं ग्रहे सम्मार्ष्टि इत्यत्र ग्रहेम इति द्वितीया विभक्त्या गृहस्येप्सितमत्वेनोद्देश्यत्वात् प्रयोजनवत्वाच्च प्राधान्यं गमयते। सम्मार्गस्तु ग्रहे प्रतिगुणभूतः प्रतिप्रधान गुण आवर्तनीयः इति न्यायात् यावन्तो ग्रहास्तेषां सर्वेषां सम्मार्गः इति निश्चये सति कति ग्रहाः सम्मार्जनीयाः इति बुभुत्साया अभावाद् उद्देश्यकत्वेकत्वं श्रूयमाणमप्यविवक्षितम्। उ यद्युचेत नेदमुद्देश्यकतम् किन्तु स्वयं विधेयं ग्रहे सम्मृज्यात् य सम्मृज्यात् तं चैकम् इति। पु तथा सति विधेभेदाद् वाक्यभेदः स्यात्। तथा बुभुत्साया अभावाद् विधानायोगाच्चोद्देश्यकता संख्या न विवक्षिता। पु उद्देश्यकतमपि किंचिद् विवक्षितम् यस्य विशेषणस्य विवक्षा विनोद्देश्य प्रतीतिर्न पर्यवस्यति। यथा तत्रैव ग्रहत्वं विवक्षितम् तद्विवक्षा विनोद्देश्य स्वरूपस्य ज्ञातुं शक्यत्वात्। तेन ग्रहजातीय साधनक सोम्यागा पूर्वार्थत्वाच् चमसेषु न सम्मार्ग इति स्थितम्। पु पशुना यजेत इत्यत्र तु यागं प्रति पशुर्विधेयत्वाद् गुणभूतः प्रतिगुण प्रधानावृत्तिर्नास्तीति कियद्भ्यः पशुभिर्यागः कर्तव्य इत्याकांक्षायामेकवचनेन प्रतीयमान विधेयगत्मेकत्वं विवक्षितम् बुभुत्सितत्वात्। पु किंच लिंगसंख्या विशेषितस्य पशुद्रव्यरूपकारकस्यपदोपात्तस्य विधेयत्वाद् विधेय पशुद्वारा तद्गतलिंग संख्यादेर्पि क्रियाङ्गत्वादेकत्वं विवक्षितम्। पु अथवा तृतीया कर्णकारक शक्त्यात्मसात्करित्योः प्रातिपदिकार्थपशुद्रव्येण सम्बन्धं नादृत्य तद्वदेव साक्षात् क्रियाङ्गत्वेन विधाने सति पश्चाद्रुनैखायनि न्यायेन परस्परमन्वयः यागाङ्गत्वेन विहितो यः पशुः स एकः पुमाश्च इति। यथा अरुण्या पिङ्गाक्षैखायन्या गवा सोम क्रीणाति इत्यत्र कारकाणा क्रियान्वयनियमात् कर्णविभक्तिभिरारुण्यपिङ्गाक्षित्वादीना चतुर्णा परस्परमन्वितानामेव सोमक्रीणान्त्वेनान्वये सत्य आरुण्यादेर् गुणस्यामूर्तस्य स्वतः क्रियासाधनत्वायोगात् क्रियासाधनैखायनि गोपरिच्छेदकत्वेन पश्चात् परस्परं पार्ष्णिकान्वयः या एकहायनि गौः सा पिङ्गाक्ष अरुणा इति तद्वत्। तदेवम् उद्देश्यक्त विशेषणं विवक्षितम् उपादेयगतं विवक्षितमिति स्थितम्। एवञ्च चित्राप्देन चित्रत्वस्त्रीत्वोभ्य विशेषित पशुकारकस्य यजेतेति पदानुदितेऽग्निशोमीय पशुयागे विधातु शक्यत्वात् कथं नामत्वमिति चेत् उपन तथा सति प्रकृतस्य प्राजापत्ययागस्य फलसम्बन्धाकांक्षस्य हानम् अप्रकृतस्य अग्निशोमीयागस्य कल्पना च स्यात्। तद्द्वयम् अयुक्तम् तस्मात् चित्राप्दं कर्मनामधेयम्। एवं तत्प्रख्यादिभ्यः अन्यत्मेन सर्वत्र कर्मनामत्वम् ऊह्यम्। अर्थवादाना तु स्वार्थप्रत्वे प्रयोजनाभावात् अध्ययन विधिविषयेण फलवदर्थज्ञानार्थत्वस्यावश्यकत्वात् विधेयगत प्राशस्त्य प्रतिपादनद्वारा विधेयकवाक्यत्या प्रामाण्यम्।
स चतुर्विध निंदा प्रशंसा प्रकृति पुराकल्पभेदा तत्र निंदार्थवादो यथा असत्रं वा एतद् यद् अच्छन्दोमम् अश्रुजं हि रजतं यो बर्हिषि ददाति पुरास्य संवत्सरात् गृहे रुदन्ति इत्यादि। प्रशंसा यथा शोभतेस्य मुखं य एवं वेद वायुर्वै क्षेपिष्ठा देवता वायुम् एव स्वेन भागधेयनोपधावति स एवेन भूमिं गमयति इत्येवमादयः। परेण महता पुरुषेणेदं कर्म कृतम् इति प्रतिपादकोऽर्थवादः प्रकृतिः यथा अग्निर्वा अकामयत् इत्यादयः। परप्रवक्तरिकार्थादि प्रतिपादकः पुराकल्पः यथा तम अश्पद धियाधियात् वा वध्यासुः इत्यादयः। तत्र निंदार्थवादस्य विधेयान्य निंदाद्वारा विधेयप्राशस्त्यप्रत्वम् अश्रुजम् इत्यादिर्जत निंदाद्वारा विधेयभूतरजतदान निषेध प्राशस्त्यप्रत्वे विरोधाभावा इतरेषा त्रयाणा साक्षात् प्राशस्त्यप्रत्वम् एव। वायुर्वै इत्यर्थवादस्य वायोः क्षिप्रगामित्वाद् अतीव प्रशस्ता देवता अतस्तद्दैवत्यं कर्म प्रशस्तम् इति विधेयदेवताक्त प्राशस्त्य प्रतिपादनद्वारा विध्येकवाक्यत्वम्। अग्निर्वा अकामयत् इत्यस्य अग्निदैवत्यो यागः पूर्वकालम् अग्निना कृतत्वात् प्रशस्तः आस्तिक्याद् इदानीम् अप्य अन्यर्यजमानैर् अवश्यं कर्तव्यः इति विधेयकर्मगत प्राशस्त्यद्वारा विध्येकवाक्यत्वम्। एवम् अन्यत्राप्यूह्यम्। क्वचित् कार्यान्तरम् अप्यस्ति यथा अक्ताः शर्करा उपदधाति इति विधौ अक्ताः इति पदेन द्रवद्रव्यसामान्येन प्रतीयते। तच्च द्रव्यं किम् इति संदेहे तेजो वै घृतम् इति अर्थवादाद् घृतम् इति निश्चीयत इति तेजो वै घृतम् इति अर्थवादस्य संदिग्धार्थनिर्णायकत्वेन प्रामाण्यम्। मंत्राणाम् अप्य अध्ययन विधिना कृत्स्नस्वाध्यायस्य फलवदर्थज्ञानार्थत्वात् फलवदर्थज्ञानार्थत्वम् एव नत्व अदृष्टार्थत्वम् दृष्टे संभवत्य अदृष्टकल्पनायोगा। प्रयोगकाले कर्मज्ञान विना कर्मानुष्ठानायोगात् कर्मोपेकम् अर्थज्ञानं मंत्रैः क्रियते। न च उपदेष्ट्रिवचनादिनाप्य अर्थस्मरण संभवाद अनुष्ठानोपपत्तिः इति वाच्यं मंत्रैर एवार्थं स्मृत्वानुष्ठाने सति फलं भवति नान्यथेति नियमांगीकारात् नियमेनादरिष्टस्याङ्गीकारात् तद्भावे तज्जन्यादृष्टलोपे तन्मूलं फलं न सिद्ध्यतीति कल्पनात्। नन्द एवं मंत्राणा स्वप्रकाशेऽर्थे विनियोग इति फलितम्। विनियोगो नाम शेषत्वेनान्वयः शेषत्व नामांगत्वम्। ततश्च इमाम अग्रिभ्नन् रश्नाम इति मंत्रस्य रश्नाग्रहण सामर्थ्यम् अस्तीति रश्नाग्रहण प्रकाशन सामर्थ्य रूपाल लिंगाद एव रश्नाग्रहणागत्वोत्पत्तेः इमाम अग्रिभ्नन् रश्नाम ऋतस्य इत अश्वाभिधानीम् आदत्ते इति वचन किमर्थम् इति चेत् न परिसंख्यार्थत्वात्। चयन प्रकरणे श्वर्षणाग्रहणम् गर्दभर्षणाग्रहेण चेति द्वयम् अस्ति। तत्र लिंगाद अश्वर्षणायां मंत्र प्राप्ताव उच्यमानाया लिंगाविशेषाद गर्दभर्षणायाम् अपि मंत्रः प्राप्तः अतो श्वर्षणायाम् एव मंत्रः कार्यो न गर्दभर्षणायाम् इति मंत्रनिवृत्तिरूप परिसंख्यार्थो यं विधि। सा च परिसंख्या त्रिदोषा स्वार्थत्यागः परार्थस्वीकारः प्राप्त बाधः चेति। तत्र अश्वाभिधानीम् आदत्ते इति वाक्यस्य अनेन मंत्रेणाश्वर्षणादान कुर्यात् इति स्वार्थः स च त्यक्तः। गर्दभर्षणातो मंत्रनिवृत्तिः परार्थः स च स्वीकृतः। गर्दभर्षणायाम्पि लिंगात् प्राप्तस्य मंत्रस्यानेन बाधश्च इति त्रिदोषा परिसंख्या गत्यभावाद् अंगीकृता। गत्यंतरे सती सा न युक्ता। एवं अष्टदोषदुष्ट विकल्पोऽप्यक्तिकोऽङ्गीकरितः। यथा यद आग्नेयोष्टाक्पालः संस्कृतः पुरोडाशो यागाङ्गत्वेनावगतः तत्रापूपविशेषस्य पुरोडाशस्य प्रकृतिद्रव्याकाङ्क्षायाम् अनियमेन यस्य कस्यचित् द्रव्यस्य प्राप्तौ व्रीहिभिर्यजेत इति वाक्याद् व्रीह्यो नियम्यन्ते एवं यवैर्यजेत इति वाक्याद् यवा अपि नियम्यन्ते। तयोर एकार्थत्वाद् विकल्पः। एवं अतिरात्रे षोडशिनं गृह्णाति इति षोडशिग्रहो विहितः। तथा नातिरात्रे षोडशिनं गृह्णाति इति प्रतिषेधात् ग्रहणाभावो विहितः। तयोर ग्रहणाग्रहण्योः परस्पर विरुद्धयोर एकस्मिन् प्रयोगे नुष्ठातुम् अशक्यत्वात् क्वचित् प्रयोगे ग्रहणानुष्ठानं प्रयोगान्तरे तद्भावानुष्ठानम् इति तत्रापि विकल्पः। स चाष्टदोष दुष्टः। तथा हि पूर्वं व्रीहिप्रयोगे यवशास्त्रस्य स्वार्थानुष्ठापकत्वलक्षण प्रामाण्यप्रत्यागः अनुष्ठापकत्वाभावरूपस्य अप्रामाण्यस्य स्वीकारः। ततः द्वितीय प्रयोगे यवानुष्ठाने पूर्वं त्यक्तं यत् प्रामाण्य तत्स्वीकारः। स्वीकृतं यद अप्रामाण्य तत्परित्यागः चेति यवशास्त्रे चत्वारः दोषाः। एवं पूर्वं यवप्रयोगे व्रीहिशास्त्रस्य स्वार्थानुष्ठापकत्वलक्षणं यत् प्रामाण्य तत्परित्यागः अनुष्ठापकत्वाभावरूपण यद अप्रामाण्य तत्स्वीकारः।
पुनः द्वितीय प्रयोगे व्रीह्यनुष्ठाने व्रीहिशास्त्रस्य त्यक्तप्रामाण्यस्वीकारः स्वीकरिता प्रामाण्य प्रत्यागः चेति व्रीहिशास्त्रे चत्वारः दोषाः इति अष्टदोष दुष्टः विकल्पः स च विकल्पः क्वचिद् एकार्थत्वाद् एक कार्यकारित्वाद् इत्यर्थः यथा व्रीह्यवयोर एकैकस्य पुरोडाशनिष्पादनक्षमत्वाद् विकल्पः क्वचिद् वचनबलात् यथा बृहत् पृष्ठः भवति इति बृहत् सामसाध्य पृष्ठनामकं स्तोत्रं विहितम् रथंतरण पृष्ठः भवति इति रथंतर सामसाध्यं पृष्ठस्तोत्रांतरण विधीयते स्तोत्रं च प्रयाजादिवद अपूर्वार्थत्वाद् अर्थकर्म साम तु संस्कार कर्मत्वाद् गुणकर्म द्वारा सामना स्तोत्र साधनत्वांगीकारात् प्रगीत मंत्र साध्यम इंद्रादिगुणिनिष्ठ गुणाभिधानं स्तोत्रम प्रगीत मंत्र साध्यन सामाभिव्यक्तर्गक्षर साध्यम इति अर्थः अप्रगीत मंत्र साध्य गुणिनिष्ठ गुणाभिधानं शस्त्रम गानक्रिया विशेषः सामः स्तोत्र साधनी भूता ऋचः स्तोत्रियाः तदेतत्त्रिवृत्त पंचशत्वादि संख्या विशेष स्तोमः इति एतेषां भेदः तथा च बृहद्रथंतर पृष्ठयोर भिन्ना पूर्वार्थत्वेनैकार्थत्वाभावेपि बृहद् वा पृष्ठं कार्यं रथंतरण वा पृष्ठं कार्यम् इति वचनबलाद् एव विकल्पः क्वचित् व्यवस्थित विकल्पः द्वितीय प्रयाजादिकर्मणि नराशंसतनूनपान मंत्रयोर एकार्थत्वाद् विकल्पः स च राजन्यवसिष्ठादीना द्वितीयः प्रयाजस्तनूनपाद अन्येषाम् इति वाक्याद् व्यवस्थित इति व्यवस्थित विकल्पः तद एवं चोदना पर पर्यायाणा विधिवाक्यानाम् अंशत्र विशिष्ट भावना विधायकत्वात् प्रामाण्यम् उद्भिदादीना नामतया अर्थवादाना विधेय प्राशस्त्यपर्त्या मंत्राणाम् अनुष्ठेयार्थ स्मारकत्या प्रामाण्यम् इति कृत्स्नस्य वेदस्यालौकिके धर्माधर्माख्येऽर्थे प्रामाण्य स्थितम् मन्वादि प्रणीताना स्मृतीनाम् अपि वेदमूलकत्वात् स्याद् अष्टकादौ धर्मे प्रामाण्यम् औदुम्बरी सर्वा वेष्टितव्या इति स्मृतिर अप्रमाणम् औदुम्बरी स्पृष्ट्वोद्गायेत इति प्रत्यक्ष श्रुतिविरुद्धत्वात् सर्वविष्टने सती श्रुत्युक्त स्पर्शनस्य कर्तुम् अशक्यत्वात् वैसर्जन होमीय वासो ध्वर्युर्गृणाति इत्यादि स्मृतिर अप्रमाणम् श्रुत्यर्थाविरुद्धत्वेपि लोभमूलकत्वात् तथा शिष्टाचारोऽपि स्मृतिद्वारा श्रुतिमूलकत्वात् प्रमाणम् मातुलसुता प्रणयनादिशिष्टाचारस्त्व अप्रमाणम् मातुलस्य सुताम् ऊढ्वा इत्यादि स्मृत्या निषिद्धत्वेन स्मृतिविरुद्धत्वात् तद एवं श्रुतिस्मृत्याचाराणा धर्माधर्मयोः प्रामाण्यम् उक्तम् स च धर्मः परस्परं भिन्नः भेदप्रमाणानि तु शब्दान्तरादीनि एक शब्दान्तरम् तथा ही यागदान होमाना यजतिद्दातिजुहोत्य प्रपर्याय शब्द प्रतिपाद्यत्वात् शब्दान्तरात् भेदः स्वस्वत्वनिवृत्तिपूर्वकं परस्वत्वापादनन्दानम् समिधो यजति इत्यादीना पंचाना वाक्यानां मध्ये एकस्य कर्मविधायकत्वम् अन्येषां तस्मिन् कर्मणि गुणविधायकत्वम् इत्यत्र नियामकाभावात् सर्वेषां सर्वविधायकत्वे स्थिते विहितस्य कर्मणः पुनर्विधान व्यर्थमिति पुनर्विविधान सामर्थ्यात् कर्मणो भेदः सिद्ध्यतीत्येतादृशस्थलेष्व विशेष पुनः श्रुतिरूपाद् यजतिपदाभ्यासात् कर्मभेदः तिस्र आहुतिर्जुहोति इत्यत्र जुहोतिपदाभ्यासाभावेपि जुहोतीत्यर्थे होमे त्रित्वसंख्यान्वयात् परस्परं भिन्नास्त्रयो होमा इति संख्ययात्र कर्मभेदः अथैष ज्योतिर्थैष विश्वज्योतिर्थैष सर्वज्योतिरेतेन सहस्रदक्षिणेन यजेत इति ज्योतिष्टों प्रकरणे श्रुतानाम्पि ज्योतिराख्याना त्रयाणा यागाना ज्योतिष्टों संज्ञापेक्षया पृथक् संज्ञाकरणात् ज्योतिष्टोमापेक्षया भेदः भिन्न संज्ञावशादेव त्रयाणा परस्परं भेद इति संज्ञया कर्मभेदः तथा तप्ते पैसी दध्य आन्यति सा वैश्वदेव्य आमिक्षा वाजिभ्यो वाजिनम् इत्यत्र वैश्वदेवी इति वाक्ये विश्वदेव देवतामिक्षाद्रव्य संबंधानुमितो यागो विधीयते वाजिभ्यो वाजिनम् इत्यत्रापि वाजिदैवत्य वाजिनद्रव्यकं कर्मान्तरं विधीयते न तु पूर्वविहिते वैश्वदेव्यागे वाजिनद्रव्यरूपो गुणो विधीयते पूर्वयागस्यामिक्षा गुणावरुद्धत्वेन तत्र वाजिनस्य निवेशायोगात् न च व्रीह्यववद् विकल्पः वाजिनामिक्षयोः संशिष्टत्वाभावात् विषमशिष्टयोर्विकल्पायोगात् वैश्वदेव्यागोत्पत्तिवाक्य एवामिक्षागुणः शिष्यत इत्युत्पत्तिशिष्टः शिष्यते विधीयत इत्यर्थः वैश्वदेव वाक्याद् उत्पन्ने कर्मणि वाक्यांतरेण शिष्टो विहितो वाजिनगुण उत्पन्नशिष्टः तयोर्मध्ये ह्युत्पत्तिशिष्टः प्रबलः कर्मोत्पत्तिवेलायाम् एव कर्माङ्गत्वेन प्राप्तत्वात् उत्पन्नशिष्टो वाजिनगुणोऽनन्तरं प्रमितोऽपि विलम्बितत्वेन दुर्बलत्वात् तत्पूर्वकर्मणि निवेशम् अल्भमानो वाजिरूपदेवतान्तरसम्बन्धात् स्ववाक्यस्य कर्मान्तरविधायकत्वम् अवगमयतीति गुणाद् भेदः तत्र घनीभूतं पय आमिक्षा शिष्टं जलं वाजिनम्
तथा कुंडपाय नामेने श्रूयते उपसद्भिश्चरित्वा मासम अग्निहोत्रं जुहोति इति। अत्र पूर्वं कर्म किंचिद अपि सन्निहितं न भवति। अपूर्व कर्म सन्निधान रूपात् प्रकरणान्तरात् प्रसिद्धाग्निहोत्र धर्मकं तन्नामकं कर्मान्तरं विधीयते। न त्वग्निहोत्र शब्देन प्रसिद्धाग्निहोत्रम नूद्य गुणविधियः प्राप्ते कर्मण्यानन्तर्यमासरूपानेक गुणविधौ वाक्यभेदापत्तेर इति प्रकरणान्तराद् अत्र कर्मभेदः। प्रसिद्धाग्निहोत्रं नैमिकाग्निहोत्रं नित्याग्निहोत्रम इति यावत्। तथा कुंडपाय नाम अयने श्रूयते उपसद्भिश्चरित्वा मासम अग्निहोत्रं जुहोति इति। अत्र पूर्वं कर्म किंचिद अपि सन्निहितं न भवति। अपूर्व कर्म सन्निधान रूपात् प्रकरणान्तरात् प्रसिद्धाग्निहोत्र धर्मकं तन्नामकं कर्मान्तरं विधीयते। न त्वग्निहोत्र शब्देन प्रसिद्धाग्निहोत्रम अनूद्य गुणविधियः प्राप्ते कर्मण्य आनन्तर्यमासरूपानेक गुणविधौ वाक्यभेदापत्तेर इति प्रकरणान्तराद् अत्र कर्मभेदः। प्रसिद्धाग्निहोत्रं नैमिकाग्निहोत्रं नित्याग्निहोत्रम इति यावत्। तद एवं शब्दांतरभ्यास संख्या संज्ञागुण प्रकरणांतरः कर्मभेदो दर्शितः। तत्र वेदादिप्रमेयोऽर्थस्त्रिविधः कृत्वर्थः पुरुषार्थ उभयार्थश्चेति। तत्र प्रयाजादिकं केवलं कृत्वर्थः। फलं तत्कर्णः च पुरुषार्थः यथा ज्योतिष्टोमादिः स्वर्गश्च। दध्यादि त उभयरूपं दधना जुहुयात् इति फलासंयुक्तवाक्येन कृत्वर्थत्वात् दधनेन्द्रियकामस्य जुहुयात् इति अनेन फलाय विधानात् पुरुषार्थत्वात्। तद उक्तम एकस्य तुभ्यरूपत्वे संयोग पृथक्त्वम् इति। संयोगो वाक्यम तस्य पृथक्त्वं भेदः एकस्य उभयार्थत्वे नियामक इत्यर्थः। कृत्वर्थे प्रयाजादौ क्रतुः प्रयोजकः। पुरुषार्थे फलं प्रयोजकम्। प्रयोजकत्वं नामानुष्ठापकत्वम् इत्यर्थः। विधिर्यदर्थं यद अनुष्ठाप्यति स तत्र प्रयोजकः। दर्शादिविधिः स्वर्गार्थं दर्शादिकम् अनुष्ठाप्यतीति स्वर्गादिर्दर्शादौ प्रयोजकः। प्रयाजादिविधियः प्रयाजान दर्शाद्यर्थम अनुष्ठाप्यतीति दर्शादिह प्रयाजाना प्रयोजकः। पुरोडाशकपालेन तुषान उपवप्ति इति तुषोपवापांगत्वेन पुरोडाशकपालं विधीयते तथापि तुषोपवापः कपालस्य प्रयोजको न भवति पुरोडाशार्थम उपात्तेनैव कपालेन तुषोपवाप सिद्धेः। किंतु पुरोडाश एव कपालस्य प्रयोजक इत्यादि ऊह्यम्। ननु विधिना सांगं प्रधान कर्तव्यत्या चोद्यते। तत्रांगाना प्रधानाना च कर्मणा बहुत्वत् क्रमेणानुष्ठान वाच्यम्। तत्क्रमनियामकं प्रमाण किम इति चेत् उक न श्रुत्यादीनाम् एव क्रमनियामकत्वात्। तथा हि अध्वर्युर्गृहपतिं दीक्षयित्वा ब्रह्माण दीक्षयति इत्यत्र त्वाश्रुत्या गृहपति दीक्षानन्तरं ब्रह्म दीक्षेति श्रौतक्रमः। समिधो यजति तनून्पातं यजति इत्यादौ विधिवक्यपाठक्रमाद् एव समिदादियागानुष्ठानक्रमः। अग्निहोत्रं जुहोति यवागु पचति इत्यत्र यवागुपाकस्य होमार्थत्वेन पाकात् पूर्वं होमस्य कर्तुम् अशक्यत्वात् पाठक्रमं त्यक्त्वार्थक्रमः स्वीकर्तव्यः। अर्थः प्रयोजनं होमादिरूपं तदर्थं क्रम अर्थक्रमः। तेन पूर्वं पाकः पश्चात् धूमः। तथा सप्तदश प्राजापत्यान् पशून् आल्भते इत्यत्र सप्तदशक्षुद्रव्यक् प्रजापतिदेवताकाः सप्तदश यागाः कर्तव्यत्वेन बोधिताः। तत्र उपाकरणाख्य आद्यः पदार्थो यतः कुतश्चिद् आरभ्य यत्र क्वचित् समापनीयः नियोजनादिकं तु येन क्रमेण उपाकरण प्रवृत्तं तेनैव क्रमेण कर्तव्यम्। कथम्? प्रकृताव अग्निशोमीय पशोर एकत्वेन उपाकरणम् आदौ कृत्वा द्वितीयक्षण एव नियोजनं तृतीयक्षण एव प्रोक्षणम् व्यवधान प्रयोजकाभावात्। अत्र तु सप्तदशपशूना सहानुष्ठेयत्ववचनात् प्रथमतो यत्र क्वचित् पशौ कृतम् उपाकरणं स्वाश्रयकर्तव्यनियोजनाय षोडशभ्यः क्षणैः व्यवधानं सहते न त्व अधिकम्। तत्रोपाकरणक्रमेण नियोजनं प्रथम क्षाव अकृत्वा पशवन्तरे नियोजनं कृत्वानन्तरं प्रथम क्षौ नियोजनकरणे षोडशक्षणाधिकक्षण व्यवधानं शास्त्रान्नुमतम् आपद्यते। तन्निरासायोपाकरणं येन क्रमेण प्रवृत्तं तेनैव नियोजनादिकं कार्यम् इति प्रवृत्तिक्रमः। तथा ज्योतिष्टोम औपवसथ्यम अहर आरभ्य क्रमेणानुष्ठेयानाम अग्निशोमीयस्वनीयानुबन्ध्याना पशूना त्रयाणा साध्यस्क्राख्ये सोम्यागे सह पशून आल्भते इति एकदानुष्ठानलक्षण साहित्यं बोधितम्। तद अपि सवनीयस्य स्थाने विहितम्। तत्र प्राकृतक्रम परित्यज्य सवनीयस्य स्थाने साहित्यावधानाद् आदौ सवनीय पशोर उपाकरणे ततोऽग्निशोमीयस्य ततो नुबन्ध्याया इति स्थानात् क्रमः। सुत्यादिवसात् पूर्वम् अहर औपवसथ्यम्।
तथा दर्शे सान्नाय धर्माणा शाखाच्छेदादीना पूर्वम आग्नेय धर्माणा निर्वापादीना चानन्तरं प्रवृत्ताव अपि मुख्ययोर आग्नेय सान्नाययाद्योर मध्य आग्नेयागस्य पूर्वम अनुष्ठानान् मुख्ययाक्रमेणादाव आग्नेय पुरोडाशस्य प्रयाच्छेषाभिघारणम् ततः पयसोभिघारणम् इति मुख्ययागक्रमाद् अभिघारणक्रम इति। एवं श्रुत्यर्थ पाठस्थान मुख्य प्रवृत्तिक्रमैर एव कर्मानुष्ठानम् अन्यथानुष्ठाने वैगुण्यम् इत्यलम्।